ॐ नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्री गुरुभ्यो नमः। भगवन्तं श्रीरामकृष्णं वावन्दयित्वा शारदा मातरं च प्रणम्य विवेकानन्दस्वामिनः च नमस्कृत्य कार्यक्रमोऽयं समारभ्यते। नमः सवायै। परमहर्षस्य विषयोऽयं यदद्य रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य संस्कृत दर्शन विभागेन विद्युत अंतर्जाल माध्यमेन ऑनलाइन द्वारा आयोजितायाम् अस्यां व्याख्यानमालायां भवतीनां च समेषां हार्दं स्वागतम्। श्रीमद् विवेकानंद स्वामी पादानां पुण्यनाम्नि स्थापित मानित विश्वविद्यालयस्य प्रतिकुलाधिपतीन् श्रीमदात्मप्रियानंद स्वामी पादान् प्रणतिपुरस्सरम् आधमर्ण्यं प्रकटयामः। अमीषां कृपाकटाक्षेण मार्गदर्शनेन च एतादृशी शास्त्रचर्चा अत्र सम्पापद्यते। संस्कृत विभागीयान् कार्यक्रमान् समोदं प्रोत्साहयद्भ्यः कुलपतिचरणेभ्यः श्रीमत् सर्वोत्तमानंद स्वामी पादेभ्योऽपि प्रणतिपुरस्सरं धन्यवादान् विनिवेद्य कार्तक्यं च प्रकटयामः। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य संस्कृत दर्शन विभाग पक्षतः लघुशब्देन्दुशेखरस्य व्याख्यानमाला आयोज्यते। तत्र प्रथम व्याख्यानमालायां विषयः रप्रत्याहार खण्डन पर्यन्त भागो भविष्यति। रप्रत्याहारस्य खण्डनं नागेश भट्टेन लघुशब्देन्दुशेखरे विहितम् अस्ति, अतः तावत् भागः अत्र प्रथम व्याख्यानमालायाम् आचार्यैः पाठ्यते। पारंपरिक शास्त्ररीत्या शेखरस्य व्याख्यानार्थम् आहूताः विद्यन्ते आचार्य श्री गणेश्वरनाथ झा महाभागाः। इमे विद्वांसः केंद्रीय संस्कृत विश्वविद्यालयस्य नवदेहली इत्याख्यस्य सेंट्रल संस्कृत यूनिवर्सिटी न्यू दिल्ली इत्यस्य एकलव्य परिसरे अगरतला नगरे व्याकरण विभागे विभागाध्यक्षत्वेन कार्यरताः सन्ति। इमे महाभागाः नेकेषु शास्त्रेषु कृतभूरि परिश्रमाः पारंगताश्च विद्यन्ते। एते व्याकरणं पुरुषोत्तम त्रिपाठी महाभागेभ्यः, अनन्तरं न्यायं राजाराम शुक्ल महोदयेभ्यः तथा वेदांत मीमांसां च मणिद्रविड़ शास्त्री महोदयेभ्यः अध्यगीषत। एतेषां पाठन शैली अत्यंता सरला सुबोधा च विद्यते। सरल शैल्यां गंभीरतमान् विषयानपि बोधयन्ति इति अमीषामेव वैशिष्ट्यम्। ईदृशानां विदुषां
व्याख्यानार्थं प्राप्तिः अत्यन्तं दुष्करा। तथापि योजकः यत्र योग्यो भवति कार्यसिद्धो तत्र न संदेहः, संदेहः नैव भवति। उक्तञ्च योजकः तत्र सुदुर्लभः इति। इत्थं हि एतत् कर्मणः सूत्रधाराः कारणीभूताः शास्त्रे प्रशासने च दक्षाः श्रीमन्तः जपसिद्धानन्दस्वामिनः एव वर्तन्ते। तेभ्योऽपि प्रणतिपुरस्सरं धन्यवादान् विनिवेदयामि। अमीषां स्वामिपादानां शास्त्रसंरक्षणस्य दृढसङ्कल्पेनैव इदं सर्वं समभूत् इति तु निश्चप्रचम्। एवं हि अत्र उत्तमव्याख्याता उत्तमसंयोजकाश्च समानाधिकरणेन समुपलब्धाः इति तु महद्भागधेयम्। उत्तम व्याख्यात्र संयोजकयोः सत्यां व्याख्यान ग्रंथोपि तादृश उत्तमेव भवेत् इति व्याख्येय ग्रन्थः अपि ईदृशः एव उत्तमो भवेत्। अतः स्वामिपादैः निर्णीतं यत् शेखरस्य एव व्याख्यानं भवतु इति। लघुशब्देन्दुशेखरः वस्तुतः सिद्धान्तकौमुद्याः व्याख्यानभूतम् अस्ति। यद्यपि लघुशब्देन्दुशेखरः व्याख्यानभूतः ग्रन्थः सन्नपि इदानीं स्वतन्त्रग्रन्थत्वेन विद्वत्समाजे परिगीयते। कौमुद्याः सिद्धान्तकौमुद्याः लेखकः भट्टोजीदीक्षिताः, तैः स्वयमपि तस्याः कौमुद्याः व्याख्यानं लिखितं। तत् स च ग्रन्थः प्रौढमनोरमा इति। तयोः द्वयोः नाम सिद्धान्तकौमुद्याः मनोरमायाश्च व्याख्यानभूत एव ग्रन्थः भवति शेखरः। तर्हि इदानीं कश्चन सन्देहो जायते। सिद्धान्तकौमुद्याः व्याख्यानं स्वयं दीक्षितैः कृतः एव अस्ति। तर्हि मूलस्य आशयः किल व्याख्यानेन स्पष्टीक्रियते। मूलकारस्य हार्दं किम् इत्येव व्याख्यात्रा प्रतिपाद्यते। तर्हि यदि स्वयं मूलकारः एव व्याख्यानं लिखति चेत् को वा मूलकारापेक्षया मूलकारस्य हार्दं ज्ञातुं शक्नोति? अवश्यं सः स्वयमेव जानाति। तर्हि मनोरमा एव सिद्धान्तकौमुद्याः सम्पूर्णम् आशयं वक्ति। तद्वारा एव सम्पूर्ण कौमुद्याः सिद्धान्तकौमुद्याः भावः अनन्तरम् आशयश्च ग्रहीतुं शक्यम् अस्ति। किमर्थं पुनः व्याख्यान्तरम् अनेन नागेश भट्टेन विरचिता इति चेत् तत्र सन्ति बहूनि कारणानि। अतः शेखरस्य अनुपादेयता इति तु न मन्तव्यम्। शेखरस्य अत्यन्तम् उपादेयता विद्यते एव। तत्र कौमुद्यां मनोरमायां वा केचन विचाराः केचन अंशाः भाष्यसम्मताः न विद्यन्ते इति नागेशस्य आशयः। तेषाम् अंशानां विचाराणां खण्डनाय अपि शेखरो लिखितः। तथैव केषचित् विद्वद्भिः मनोरमायाः व्यर्थः खण्डनं कृतम्। मनोरमायां ये सिद्धान्ताः निर्दुष्टसिद्धान्ताः तेषाम् अपि खण्डनं विहितम् अस्ति।
बलात् तत् सर्वैरपि ज्ञायते। तत्र जगन्नाथ प्रणीत मनोरमा कुचमर्दनम इत्यादि ग्रंथाः प्रसिद्धाः एव सन्ति। तेषामपि ग्रन्थानां खण्डनाय नागोजी भट्टेन, महामोहोपाध्याय नागोजी भट्टेन अयं ग्रन्थः लिखितः। अतः शेखरस्य भाष्यविरुद्ध सिद्धान्तानां खण्डनाय, मनोरमायां निर्दुष्ट सिद्धान्तानां खण्डनाय प्रवृत्त ये अन्य ग्रन्थाः तेषां खण्डनाय च शेखरस्य उपादेयता विद्यते। स्वयं शेखरकारो लिखति नाम मंगलग्रन्थे एव, मंगलाचरणे एव प्रतिज्ञामेव करोति। नाम लघुशब्देन्दुशेखरः तनुते। कीदृशं लघुशब्देन्दुशेखरं तनुते? मनोरमो मार्ददेहं। तर्हि मनोरमा उमा, मनोरमा उमा सा एव अर्धं देहो यस्य। मनोरमो उमा सा एव अर्धं देहो यस्य सः मनोरमो मार्ददेहः। अतः मनोरमा ग्रंथ एव शेखरस्य अर्धं देहः भवति। अतः मनोरमायाः संपूर्णतया खण्डनार्थं प्रवृत्तम् इत्यपि नास्ति। ये सुसिद्धान्ताः तत्र विद्यन्ते, दोषरहिताश्च विद्यन्ते, तेषां भूरिशः मण्डनमपि नागेश भट्टेन बलवद्भिः हेतुभिः कृतम्। तथैव अस्तु तर्हि सर्वेषां मनोरमा उक्त सिद्धान्तानां मण्डनमेव अस्ति चेत् तर्हि तत्तु तेनैव ज्ञायते इमे सिद्धान्ताः निर्दुष्टा इत्येव भवतु। तर्हि पुनः अस्य अनुपादेयता इति भाति। इति चेत् तथापि नास्ति। मनोरमायां ये भाष्य असम्मत अंशाः तेषां खण्डनमपि अस्ति इत्यपि अनेनैव ध्वन्यते मनोरमो मार्ददेहः इति। तर्हि मनोरमोमायाः अर्धं द्यति। द्यति नाम द्वौ अवखण्डने। अतः मनोरमोमायाः अर्धं द्यति, खण्डयति मनोरमो मार्ददा। तादृशी इह चेष्टा यस्य सः मनोरमो मार्ददेहः, सः शेखरः। लघुशब्देन्दुशेखरः नाम लघवा ये शब्दाः त एव इंदु यस्य सः लघुशब्देन्दु तस्य शेखरः लघुशब्देन्दुशेखरः। एवं च यद्यपि अयं ग्रन्थः व्याख्याभूतो भवति तथापि अस्य व्याख्यात्वेन विद्वत् समाजे प्रतिष्ठा न, अपितु स्वतंत्र ग्रन्थत्वेन। इदं क्वापि अस्माभिः न दृष्टं स्यात् यत् कश्चन ग्रन्थः, काचित् व्याख्या ग्रन्थत्वेन विद्वत् समाजे प्रतिष्ठितः स्यात्। किन्तु शेखरः व्याख्याभूतः अस्ति चेदपि ग्रन्थत्वेनैव विद्वत् समाजे आद्रीयमाणो अस्ति। इत्थं हि शेखरस्य अस्ति अत्र महती अपेक्षा। तत्र उदाहरणत्वेन यदि पश्यामश्चेत् किं शेखरकारेण क्वापि तादृशं केवल प्रतिज्ञा एव कृता वा अथवा वास्तविकरूपेण अपि मनोरमायाः खण्डनं कृतं वा अथवा मनोरमायाः मण्डनं कृतं वा इति चेत् मनोरमायाः मण्डनार्थं तु प्रायः बहवः अंशाः सन्ति। तथैव बहवः अंशाः मनोरमायाः खण्डनार्थमपि वर्तन्ते एव। तत्र अस्य नागेशभट्टस्य शेखरस्य अपूर्वम् उदाहरणं तावत् भवति खण्डनस्य, मनोरमा खण्डनस्य रप्रत्याहारः। मूले सिद्धान्तकौमुद्यां दीक्षितैः लिखितं येषाम् अन्ते इतः लणसूत्रे अकारश्च
लणसूत्रस्थ अकारोपि इत्संज्ञकः अस्ति। तेन अन्त्येन इता सहित आदि रेफः मध्यगानां रकार रेफ लकारयो संज्ञको भवति संज्ञा भवति इति कृत्वा रप्रत्याहारस्य सिद्धिः भवति। एवं च रप्रत्याहारे द्वौ वर्णौ समागच्छतः रेफ लकारो, अतः तवल्कारः इत्यादीनां सिद्धिर्भवति। अस्य मूलं तु तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र तवल्कार सिद्धि प्रसंगे भगवता भाष्यकारेण उक्तम्। तवल्का उरण् रपरः लपरत्वं वक्ष्यामि, लपरत्वं वक्ष्यामि, वक्ष्यामि इत्यस्य वच परिभाषणे इत्यस्य अर्थः कैयटेन व्याख्यास्यामि इति वर्णितम्। कथं व्याख्यास्यामि? रप्रत्याहारत्वेन व्याख्यास्यामि। अतः रप्रत्याहारः अस्ति, तेन च उरण् रपरः, रपरः नाम रेफः रप्रत्याहारः, तत्र सः प्रत्याहारः, अतः ऋकारश्चेत् रपरो भवति, लृकारश्चेत् लपरो भवति। एवं च अर् अल् इत्यत्वेन तवल्कारः इति रूपं सिद्ध्यति। तदेव पन्थानम् अनुसृत्य कौमुदीकारैः लिखितं लणसूत्रे अकारश्च लणसूत्रस्थ अकारोपि इत्संज्ञकः अस्ति। तेन प्रत्याहारसिद्धिर्भवति रप्रत्याहारः। अतः रप्रत्याहारस्य मण्डनाय रप्रत्याहारस्य मण्डन परंपरा काचित् समागता। तदा आरभ्य रप्रत्याहारः अस्ति इति बहुकालं यावत् तथा आसीत्, रप्रत्याहारः आश्रियते स्म। किन्तु नागेशभट्टः भाष्यतत्त्वविदः सः किं लिखति? परे तु अस्य अनुनासिकत्वमेव नास्ति, अनुनासिकत्वाभावात् अनुनासिकत्व अभावैव अत्रस्थ अकारे अस्ति इति। नाम बीजमेव खण्डितम्। अनुनासिको भवति चेत् तुल्यास्य प्रयत्नम् अनुनासिको भवति चेदेव उपदेशे जनुनासिक इत्यनेन इत्संज्ञा भवति। ततः परं तेन इता सहित आदि मध्यगानां स्वस्य च संज्ञा भवति इति वक्तुं शक्यते। किन्तु अस्य अनुनासिकत्वमेव नास्ति चेत् इत्संज्ञा एव न भवति। इत्संज्ञा न भवति चेत् प्रत्याहारस्य सिद्धि विषये प्रश्नः एव नोत्पद्यते। तस्मात् रप्रत्याहारः अस्ति इति कौमुदीकाराणां मतं, मनोरमाकाराणां मतं अथवा कैयट प्रभृतीनां मतं। नास्ति इति नागेशानुयायिनः नागेशभट्टेन इदं मतम् आरब्धं यत् रप्रत्याहारः नास्ति। कुतः तत्? तेन हेतवः तत्र प्रदर्शिताः। तत्र हेतुत्रयं भाष्यकाराणां सम्मति, वार्तिककाराणां सम्मति, सूत्रकाराणां सम्मति च दर्शिता। क्रमेण तत्र यदि रप्रत्याहारः स्यात्, सूत्रकाराणां मते यदि रप्रत्याहारः स्यात्, तर्हि अतोल्रान्तस्य इत्यत्र भगवान् पाणिनि अतोरान्तम् इति उच्चारयेत्, लकारं न उच्चारयेत्। यतोहि रेफ इति उच्चारणेनैव द्वयोः ग्रहणं सम्भवति, रेफलकारयोः यदि प्रत्याहारः अस्ति चेत्। तस्मात् अतोल्रान्तस्य रश्च लश्च लरौ तौ अन्ते रान्तः इति कथनापेक्षया अतोरान्तस्य इत्येव वदेत्। किन्तु भगवता पाणिना रेफ लकारयोः द्वयोः उच्चारणं कृतं, तेन ध्वन्यते यद् रप्रत्याहारः नास्ति इति सूत्रकाराणां मते रप्रत्याहारस्य खण्डनं कृतं। तथैव यदि रप्रत्याहार अन्त्येन इता अकारेण रप्रत्याहारः साधयितुं शक्यते, तर्हि अन्येपि प्रत्याहारः भवितुमर्हन्ति। यथा यप्रत्याहारोऽपि भवतु, तर्हि यप्रत्याहारोऽपि भवति चेत् यणोमयो द्वे वाच्यः इत्यत्र किम् इदानीं यः मयो द्वे वाच्य इति वक्तव्यमासीत्, अर्धमात्रस्य लाघवता भविष्यति। किन्तु वार्तिककारेण यणः इत्येव उच्चारितं, यः य इति न उच्चारितम्। अतः यप्रत्याहारः वार्तिककारेणापि नाश्रितम्।
तस्मात् वार्तिकाराणां मतेपि यप्रत्याहारः रप्रत्याहारो वा नास्ति। तथैव भाष्यकारेण अनुबन्धानां प्रत्याहारे ग्रहणं कुतो न भवति इत्यस्य समाधानदानकाले आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः इति हेतुत्रयं दर्शितम्। आचारात् आचार्य व्यवहारात् अप्रधानत्वात् अचाम अक्षु हलाम हल्सु अनन्तरं लोपश्च बलवत्तरः इति उक्तम्। अतः बलवत्तर लोपेन अनुबन्धवर्णानाम् अपाहारः क्रियते, अतः तेषां प्रत्याहारघटकत्वं नास्ति इति भगवता हार्दम्। किन्तु यदि रप्रत्याहारः स्यात् तर्हि भाष्योक्त तृतीया हेतु अव्यापकत्वापत्तिः। अत्र अनुमान विषयः अस्ति। महान् ग्रन्थः महान् विषयश्च वर्तते, आचार्य विस्तरेण पाठयिष्यन्ति एव। तत्र सामान्यतया मया इदम् उक्तं, नाम अत्र अनुमानेन कथं किं साध्यते? प्रत्याहारे नाम प्रत्याहार घटका ये वर्णाः तेषां तेषु वा बोध्यता न भवति, घटकत्वं न भवति। कुतः? लोपशास्त्रीय उद्देशतावच्छेदक आक्रान्तत्वात्। तर्हि यस्मिन् इत्संज्ञा योग्यता अस्ति सः अनुबन्धः। अतः अनुबन्धाः पक्षः बोध्यत्व अभावः साध्यं लोपशास्त्रीय उद्देशतावच्छेद आक्रान्तत्वम् इति हेतुः। अतः यस्य पक्षत्वम् अनुबन्धत्वं तस्मिन् सर्वत्रापि बलवत्तर लोपशास्त्रीय उद्देशतावच्छेद आक्रान्तता भवेत्, किन्तु अस्मिन् अकारे न भवति। कुतः? यदा हल प्रत्याहारस्य सिद्धिर्जायते तस्मिन् समये अच प्रत्याहारस्य निष्पत्तिर्नास्ति। अच प्रत्याहारस्य निष्पत्तिर्नास्ति चेत् वाक्यार्थ ज्ञानं प्रति पदार्थ ज्ञानं कारणम् इतिवत् समुदाय ज्ञानं प्रति घटक ज्ञानं कारणं भवति। एवं च उपदेशे जनुनासिक इति सूत्रस्य सम्पूर्णस्य ज्ञानाय आदौ तद् अच किं तद् घटकानां ज्ञानं भवेत्, किन्तु अस्मिन् समये तु अच नाम किम् इति न ज्ञायते। तस्मात् अच पदस्य शक्ति ज्ञानं नास्ति। अतः उपदेशे जनुनासिक इति सूत्रस्य प्रवृत्ति हल प्रत्याहार सिद्धि समये भवितुं नार्हति। तर्हि तत्र हल प्रत्याहारस्य सिद्धि समये लकार उत्तरवर्ती अकारस्य इति संज्ञा विधातुं सूत्रमेव नास्ति। केनापि सूत्रं तत्र विधातुं न शक्यते इति संज्ञा। किन्तु तस्मिन् अनुबन्धता तु अस्ति। अनुबन्धता अस्ति, किन्तु लोपशास्त्रीय उद्देशतावच्छेद आक्रान्तत्वं नास्ति। अतः हेतो अव्यापकत्वापत्तिः। यद्यपि हेतो अव्यापकत्वापत्ति नाम साध्यापेक्षया अव्यापकत्वं न, किन्तु पक्षापेक्षया अव्यापकत्वापत्ति दीयमाना अस्ति। इत्यत्रापि विस्तरेण चर्चा भविष्यति। नाम पक्षतावच्छेदकावच्छेदेन अनुमितो हेतुः पक्षापेक्षया व्यापको भवेत्, अन्यथा पक्षतावच्छेदकावच्छेद अनुमिति भवितुं नार्हति। एवं च किमागतम्? तस्मिन् अकारे अनुबन्धत्वम् अस्ति, अनुबन्ध योग्यता तु अस्ति, किन्तु बलवत्तर लोपशास्त्रीय उद्देशतावच्छेद आक्रान्तता नास्ति इति कृत्वा भगवता किमुक्तं? लोपशास्त्रीय आचारात् अप्रधानत्वात् लोपस्य बलवत्तरः, बलवत्तर लोपेन अपाहारः क्रियते, अतः अनुबन्धानां घटकत्वं न भवति इति यद् हेतुः दत्तः तस्य अव्यापकत्वापत्तिः। तस्मात् भाष्य विरोधोऽपि अस्ति। एवं च नागेशेन सूत्रकाराणां वार्तिकाराणां भाष्यकाराणां सम्मति दर्शिता यद् रप्रत्याहारः नास्ति इत्यत्र। एवं च तत्र विस्तरेण चर्चा आचार्यैः विधास्यते एव। तथैव अन्येपि उदाहरणानि नागेशभट्टस्य क्वचित् निरीक्षितैः विषयस्य किञ्चित्
तथा रूपेण विस्तरेण वा अथवा अंशस्य त्यागः कृतः तत्रापि नागेशेन शेखरे तत् सूक्ष्मदृष्ट्या सः विषयः प्रतिपादितः। यथा अनलविदो इत्यस्य अर्थनिरूपणावसरे दीक्षितैः उक्तम् अलवृत्ति धर्मावच्छिन्न उद्देश्यता के विदो आदेशो न स्थानिवत्। तै अलवृत्ति धर्मावच्छिन्न उद्देश्यता के विदो आदेशो न स्थानिवत् तद्धर्म एव अल्पव्याप्य धर्मः इति उक्तम्। अतः अल्पव्याप्यत्वम् इति विशेषणम् अलवृत्ति धर्मे तैः स्वीकृतम्। किन्तु नागेश भट्टः एवं न स्वीकृतवान्। तेन अर्थद्वयमपि स्वीकृतम्। स्थानीभूतो यो अल् तद्वृत्ति धर्मः अल्पव्याप्यो वा न वा तद्वृत्ति धर्मावच्छिन्न उद्देश्यता के विदो आदेशो न स्थानिवत् इति एकम्। अपरं दीक्षिते यद् स्वीकृतम् स्थान संबंधी यो अल् तद्वृत्ति अल्पव्याप्य धर्मावच्छिन्न उद्देश्यता के विदो आदेशो न स्थानिवत् इति अर्थद्वयमपि स्वीकृतम्। किमर्थम् अर्थद्वयं स्वीकृतम्? दीक्षितोक्त अलवृत्ति अल्पव्याप्य धर्मावच्छिन्न उद्देश्यता के विदो आदेशो न स्थानिवत् इति अल्पव्याप्यत्वं यदि धर्मे विशेषणं दीयते चेत् कार्यं न सिद्ध्यति वा इति चेत् न सिद्ध्यति। कुतः? धिन्वन्ति इत्यत्र दोषः भवति। धिन्वन्ति इत्यत्र किं क्रियते? उकारः अस्ति, उकारस्य स्थाने वकारः क्रियते, यणादेशः। तत्र उकारवृत्तियः धर्मः अस्ति सः धर्म आर्धधातुकत्वं तच्च आर्धधातुकत्वम् अल्पव्याप्य धर्मावच्छिन्न विधिर्नास्ति। आर्धधातुकत्वम् अल्यपि अस्ति अनल्यपि अस्ति। तस्मात् अल्पव्याप्य धर्मावच्छिन्न उद्देश्यता को विधि नास्ति इति कृत्वा स्थानोद्भावनिषेधस्य प्रसंगः न स्यात्। अतः दीक्षितानां मते अत्र दोषः भवति। किन्तु नागेशेन अत्र एतदर्थमेव किं स्वीकृतं? स्थानीभूतो यो अल् स्थानीभूतः कः? उकारः। तद्वृत्तिधर्मः अल्पव्याप्यो वा न वा तदवच्छिन्न उद्देश्यता के विदो आदेशो न स्थानिवत् इति कृत्वा स्थानोद्भावस्य निषेधः अत्र भवति। एवं च ईदृश सूक्ष्म विषयाः नागेशेन बहुत्र शेखरे वर्णिताः सन्ति। ये च विषयाः केवल शेखर अध्ययनेन एव अस्माभिः ज्ञातुं शक्यन्ते इति कृत्वा एव अत्र शेखरस्य पाठो वा पंक्तिशः पारंपरिकरीत्या पाठो भवतु इति स्वामिपादैः निर्णीतम्। इत्थं हि अत्र विस्तरेण लघुशब्देन्दु शेखरस्थ विषयानां पाङ्क्तपाठो भविष्यति। अस्यां व्याख्यानमालायाः निर्विघ्न परिसमाप्तये शिष्टाचार अनुमिति श्रुतिबोधित कर्तव्यताकं मंगलम कुर्मः। तदर्थम अहम प्रिय अंतेवासिनं सुरदीप वंदोपाध्यायं छात्रम् अनुरुन्धे। श्री गुरुभ्यो नमः। हरिः ओम। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। हरि ओम तत्सत्। मंगलम मंगलाचरणं कृतवते
प्रियाय सुरदीप वंदोपाध्यायाय धन्यवादः। इतश्च श्रीमन्तः गणेश्वरनाथ झा महोदयाः व्याख्यारम्भं कृत्वा अस्मान् अनुगृह्णन्त्विति सम्प्रार्थ्यन्ते। महोदयानां व्याख्यानार्थं पुनः हार्दं स्वागतम्। वयम् अपि सर्वेपि छात्राः सश्रद्धया व्याख्यानम् आचार्याणां पाठः श्रोष्यामः इति विनिवेद्य मद्व्यापारात् विरमामि। श्री गुरुभ्यो नमः। आदिशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। परमादरणीयान् परमपूज्यान् स्वामी चरणान् साष्टांगं प्रणिपत्य अत्र समुपस्थितान् विदुषः प्रणम्य यथामति यथाकालं प्रदत्तं विषयम् उपस्थापयितुम् उपक्रमे। मम कृते विषयः निर्धारितः वर्तते लघुशब्देन्दुशेखरः। अतः निर्धारितं विषयम् अद्य अस्याम् अन्तर्जालीय माध्यमेन सम्पद्यमानायां संगोष्ठ्यां लघुशब्देन्दुशेखरस्थं विषयं प्रतिपादयामि। लघुशब्देन्दुशेखरः श्रीमता नागेशभट्टेन विरचितः वर्तते। अयं ग्रन्थः भट्टोजिदीक्षितप्रणीतस्य सिद्धान्तकौमुदी नामक ग्रन्थस्य टीकाग्रन्थः इति भवन्तः सर्वे जानन्त्येव। अस्माकं परंपरा वर्तते यत् आचार्यैः ग्रन्थनिर्माणात् पूर्वं समाप्तिकामो मङ्गलमाचरेत् विघ्नध्वंसकामो मङ्गलमाचरेत् इति शिष्टाचारान्वित श्रुतिबोधित इति कर्तव्यताकत्वेन मंगलाचरणं कुर्वन्ति। अतः श्रीमद्भिः नागोजिभट्टैरपि आदौ मंगलाचरणं कृतम्। तच्च मंगलं पातंजले महाभाष्ये कृतभूरि परिश्रमः शिवभट्टसुतो धीमान् सती देव्यास्तु गर्भजः याचकानां कल्पतरो ररिकक्षहुतासनात् शृङ्गवेरपुराधीशात् रामतो लब्धजीविकः नत्वा फणीशं नागेशस्तनुते अर्थप्रकाशकम् मनोरमो मार्धदेहं लघुशब्देन्दुशेखरम् इति पद्यत्रयात्मकं मंगलाचरणं नागेशभट्टैः कृतम्। अत्र प्रथमं पद्यं वर्तते
पातंजले महाभाष्ये कृतभूरि परिश्रमः शिवभट्टसुतो धीमान् सती देव्यास्तु गर्भजः। पातंजले महाभाष्ये कृतभूरि परिश्रमः एतत् एवंच शिवभट्टसुतः धीमान् सती देव्यास्तु गर्भजः। एतत् सर्वमपि नागेशस्य विशेषणम्। अग्रे नत्वा फणीशं नागेशः इति वर्तते। अन्तिमे पद्ये तत्र नागेशस्य इदं विशेषणम्। कीदृशः नागेशः वर्तते तर्हि पातंजले महाभाष्ये कृतभूरि परिश्रमः कृतमहापरिश्रमः। अथ च कीदृशः नागेशः वर्तते शिवभट्टसुतः शिवभट्टस्य पुत्रः। अथ च सती देव्याः गर्भजः अयं नागेशः वर्तते। तादृशः नागेशः फणीशं नत्वा विशेषण विशिष्टं लघु शब्देन्दुशेखरं तनुते इति तत्र अन्वयः। अधुना पातंजले महाभाष्ये इत्यत्र महाभाष्ये पातंजल इति विशेषणं प्रदत्तं वर्तते। पातंजले इत्युक्ते पतंजलिना निर्मितम् इति पातंजलं। तस्मिन् पातंजले अत्र शेषे इति लक्षणसूत्रेण अत्र पतंजलि शब्दात् अण प्रत्ययः। एवंच पतंजलि निर्मिते महाभाष्ये अयं नागेशः कृतभूरि परिश्रमः वर्तते। कृतः भूरि परिश्रमः येन असौ कृतभूरि परिश्रमः कृतमहापरिश्रमः इत्यर्थः। अत्र इदं विचारणीयं वर्तते यत् महाभाष्ये पातंजलत्व विशेषणं किमर्थम्। यतोहि संभव व्यभिचाराभ्यामेव विशेषणस्य सार्थक्यं वक्तव्यम्। अत्र महाभाष्य इति कथनेनैव पतंजलि प्रणीत भाष्यस्य ग्रहणं संभवति। यतोहि सर्वेष्वपि भाष्येषु पतंजलि प्रणीत भाष्यस्यैव महत्वात् पतंजलि प्रणीत भाष्यमेव महाभाष्यम् इति कथ्यते। अतः महाभाष्ये कृतभूरि परिश्रमः एतावन्मात्रोक्तावपि पतंजलि प्रणीतत्वस्य लाभः संभवत्येव, व्यभिचारः न वर्तते। अतः व्यभिचारावारकत्वात् पातंजलत्व विशेषणस्य सार्थक्यं नास्ति इति प्रश्नः। तस्य समाधानम् उच्यते। इतः पूर्वं भाष्यस्य पतंजलि प्रणीत भाष्यस्यैव महत्वं वर्तते। पतंजलि प्रणीत भाष्यमेव महाभाष्यं कथ्यते। तत्र कः हेतुः? तर्हि उच्यते भाष्ये महत्वं नाम इष्टिघटितत्वम्। अन्येषु शांकर भाष्यादिषु इष्टिघटितत्वं नास्ति,
केवलं पतंजलि प्रणीत महाभाष्ये एव इष्टिघटितत्वं वर्तते। यथा त्यदादिनामः इति सूत्रं वर्तते। त्यदादिनाम् अकारान्तादेशस्याद् विभक्तौ परतः इति सूत्रस्य अर्थः। सूत्रघटकं त्यदादिपदं समस्तं वर्तते। तत्र त्यद आदिर येषां ते त्यदादयः तेषां त्यदादीनाम् इति बहुव्रीहि समासः। एवञ्च बहुव्रीहि समास लभ्यः अर्थः त्यदादि घटित समुदाय रूपः अर्थः। तस्मिन् समुदाये युष्मद् अस्मद् भवतु किम् इत्येतेषां शब्दानामपि प्रविष्टत्वात् त्यदादि शब्देन भवदादि शब्दानामपि ग्रहणं प्राप्नोति। एवञ्च भवत्सु इत्यवस्थायां त्यदादिनामः इति सूत्रेण अत्र अत्वं प्राप्तं। किं सु इत्यवस्थायां त्यदादिनामः इति सूत्रेण अत्वं प्राप्तं। तच्च अत्वं नेष्टम्। अतः तदर्थं कश्चन यत्नः कर्तव्यः। तत्र भगवता भाष्यकृता द्विपर्यन्तानामेव इत्युक्तं त्यदादिनामः इति सूत्रभाष्ये। अर्थात् त्यदादिनामः इति सूत्रघटक त्यदादि शब्देन द्विपर्यन्ताः त्यद इत्यत आरभ्य द्विपर्यन्ताः शब्दा एव गृह्यन्ते। अतः त्यदादि शब्दस्य शक्तिः त्यद इत्यत आरभ्य द्विपर्यन्त शब्देषु एव वर्तते। तत्र युष्मद् अस्मद् भवतु किम् इत्येतेषां शब्दानां घटकतया अप्रविष्टत्वात् विभक्तौ परतः तेषाम् अकारान्तादेशापत्तिः नास्ति। तर्हि तत्र प्रश्नः जातः यत् त्यद आदिर् येषां ते त्यदादयः इति व्युत्पत्तिलभ्य अर्थेन द्विपर्यन्तेषु शब्देषु एव त्यदादीनां शक्तिः इति कुतः निर्धार्यते, कुतः निश्चीयते? तर्हि उच्यते भगवतः भाष्यकारस्य तादृशी इच्छा वर्तते। द्विपर्यन्तानामेव इष्टिः। इष्टि इत्युक्ते इच्छा। भगवतः भाष्यकारस्य इच्छा वर्तते यत् त्यदादि शब्दस्य द्विपर्यन्तेषु शब्देषु एव शक्तिः इति भगवतः भाष्यकारस्य इच्छा वर्तते। एतादृश इष्टिघटितत्वं पतंजलि प्रणीत भाष्ये एव वर्तते। अतः अधः भाष्यमेव महाभाष्यं न तो इतरद् भाष्यम्। तस्मात् महाभाष्य इति कथनेनैव पतंजलि प्रणीतस्य भाष्यस्य ग्रहण संभवे। महाभाष्ये पातंजलत्व विशेषणं किमर्थम् इति प्रश्नः। तस्य प्रश्नस्य समाधानम् उच्यते यत् अत्र गाम् अश्वम् इत्यादौ यथा चकारं विनापि समुच्चयः गम्यते तदवत् अत्रापि चकारं विनापि समुच्चयस्य प्रतीतिः भविष्यति। एवञ्च पातंजले इति पृथक् पदं महाभाष्ये इति पृथक् पदं। महाभाष्ये पातंजलत्व विशेषणं नास्ति, अपितु अधः पदं स्वतंत्रतया अर्थोपस्थापकं वर्तते। एवञ्च पातंजले इत्युक्ते योगशास्त्रे, महाभाष्ये इत्युक्ते
पतंजलि प्रणीत महाभाष्ये व्याकरण महाभाष्ये एवंच योगशास्त्रे महाभाष्ये च कृतभूरि परिश्रमः अयम् अर्थः लब्धः। अपरं समाधानं यत् पतंजलि प्रणीत महाभाष्यस्य पातंजलं महाभाष्यम् इति समुदितमेव नाम वर्तते। केवलं महाभाष्यम् इति नाम नास्ति, अपितु पातंजलं महाभाष्यम् इति समुदितं विशिष्टमेव नाम वर्तते। अतः पातंजले महाभाष्ये इति उभाभ्यां पदाभ्यां पतंजलि प्रणीत महाभाष्यस्य बोधः भवति। तर्हि तत्र प्रश्नः स्यात् केवलं महाभाष्ये महाभाष्ये इति प्रामाणिकानाम् उक्तिः असङ्गता स्यात्, यतोहि बहुषु ग्रन्थेषु नागेश भट्ट प्रभृतिभिः आचार्यैः महाभाष्ये भाष्ये ध्वनितैषा एतादृशं वचनम् आचार्यैः कथितं वर्तते। अधुना तस्य असङ्गतिः स्यात् तर्हि उच्यते सत्यभामा भामा इतिवत् अत्र पदार्थबोधनेच्छया पदैकदेशस्य प्रयोगः, यथा वाक्यार्थबोधनेच्छया वाक्यैकदेशस्य प्रयोगः भवति, तदवत् पदार्थबोधनेच्छया पदैकदेशस्यापि प्रयोगो भवति। तर्हि पातंजल महाभाष्य रूपार्थबोधनेच्छया महाभाष्य रूप पदैकदेशस्य भाष्य रूप पदैकदेशस्य वा प्रयोगः प्रामाणिकानां वर्तते। अतः समुदितस्य पातंजल महाभाष्य इत्यस्य संज्ञात्व स्वीकारेपि प्रामाणिकानां वचनस्य असंगतिः न भवति। तस्मात् समुदितम् एव अतः नाम वर्तते। अतः अत्र चकारं विनापि समुच्चयः गम्यते इत्यस्य कल्पना न कर्तव्या भवति। तर्हि पातंजले महाभाष्ये कृतभूरि परिश्रमः। पातंजले महाभाष्ये अयं नागेशभट्टः कृतमहाश्रमः वर्तते। एवं हि परंपरायां श्रूयते नागेशभट्टः स्वस्मात् गुरोः हरिदीक्षितात् 18 वारं महाभाष्यम् अधीतवान्। अतः महाभाष्ये अस्य विदुषः महान् परिश्रमः वर्तते। अतएव अयं नागेशभट्टः पातंजले महाभाष्ये कृत महापरिश्रमः वर्तते। द्वितीयं विशेषणं वर्तते शिवभट्टसुतः धीमान् सतीदेव्यास्तु गर्भजः। शिवभट्टसुतः धीमान् सतीदेव्यास्तु गर्भजः, एतत् तृतीयमपि विशेषणं नागेशस्य। तर्हि पातंजले महाभाष्ये कृतभूरि परिश्रमः धीमान् नागेशः लघुशब्देन्दुशेखरं तनुते इति तत्र अन्वयः। अधुना धीमत्वमपि नागेशस्य विशेषणं वर्तते। इदं विशेषणं किमर्थं? तर्हि शंका निराशाय
धीमत्वं नागेशस्य विशेषणं। कीदृशी शंका? तर्हि केवलम् अयं नागेशः महाभाष्ये कृतभूरि परिश्रमः वर्तते, किन्तु स्वस्य प्रतिभा नास्ति, स्वस्य बुद्धिः नास्ति इति शंका जायेत। अस्याः शंकायाः निवारणार्थं धीमत्वं नागेशे विशेषणम्। तर्हि अयं महाभाष्ये कृतभूरि परिश्रमः सन् धीमान् अपि वर्तते, स्वस्यापि प्रतिभा वर्तते, स्वस्यापि तर्कशक्तिः ऊहापोह शक्तिः वर्तते इति बोधनाय नागेशे धीमत्वं विशेषणम्। तर्हि पातंजले महाभाष्ये कृतभूरि परिश्रमः धीमान् नागेशः, एतावत् पर्यन्तम् अर्थः जातः। अधुना द्वितीयम् अपरं विशेषणं वर्तते शिवभट्टसुतः। अयं नागेशः कीदृशः? तर्हि शिवभट्टस्य सुतः पुत्रः आत्मजः वर्तते अयं नागेशः। तर्हि इदं विशेषणं किमर्थम्? तर्हि उच्यते अयं महाभाष्ये कृतभूरि परिश्रमः अस्ति, धीमान् अस्ति, किन्तु अस्य यदि पिता दुष्टः स्यात्, माता वा व्यभिचारिणी स्यात्, तर्हि पित्रोः दुष्टत्वे पितृनिष्ठः दोषः पुत्रेपि उपसंक्राम्यति। अतः पितुः दोषाः पुत्रेपि आगमिष्यन्ति, तस्मात् अयं नागेशः दुष्टः इति कस्यचित् भ्रमः स्यात्, कस्यचित् एवं शंका स्यात्। तां शंकां परिहर्तुं शिवभट्टसुतः इति विशेषणं दत्तम्। अर्थात् शिवभट्टस्य शिवसदृशस्य अयं पुत्रः सुतः वर्तते। तर्हि अस्य ग्रन्थकर्तुः पिता शिवसदृशः। भगवान् शिवः यथा अत्यन्तं निर्दुष्टः दोषादिरहितः, तद्वत् अस्य ग्रन्थकर्तुः पिता अपि दोषादिरहितः वर्तते इति बोधनाय शिवभट्टसुतः सतीदेव्यास्तु गर्भजः एतद्द्वयमपि विशेषणं नागेश इत्यत्र प्रदत्तं वर्तते। तर्हि अधुना पित्रोः दोषशंका उभाभ्यां विशेषणाभ्यां वारिता भवति। तर्हि शिवभट्टसुतः सतीदेव्यास्तु गर्भजः, अत्र सतीदेव्यास्तु गर्भजः, सतीदेव्याः गर्भात् अयं जन्यः वर्तते। तर्हि सतीदेव्यास्तु गर्भजः। अत्र सतीदेव्याः सुतः इति किमर्थं नोक्तं, गर्भजः इति किमर्थम् उक्तं? तर्हि उच्यते यत् धर्मशास्त्रे अनेक विधाः पुत्राः उक्ताः वर्तन्ते। कश्चन दत्तक पुत्रः भवति, कश्चन औरस पुत्रः भवति, कश्चन गर्भज पुत्रः भवति। तर्हि अयं नागेशभट्टः दत्तक पुत्रः नास्ति, अपितु सतीदेव्याः गर्भात् उत्पन्नः वर्तते इति बोधनाय साक्षात् पाराम्बायाः सतीदेव्याः एव अयं पुत्रः इति बोधयितुं गर्भज इति नागेशभट्टैः उक्तम्। एवञ्च सतीदेव्यास्तु गर्भजः,
सती देवी इत्यत्र सती चासौ देवी च इति सती देवी तस्याः सती देव्याः इति समानाधिकरण कर्मधारय समानाधिकरण तत्पुरुष समास स्वीकारे अत्र पुंबद्भावस्य प्राप्तिः भवति। तर्हि पुंबद्भावः कुतो न नागेशभट्टैः कृतः तर्हि उच्यते अयं योगरूढ़ शब्दः वर्तते सती देवी सतीं पातिव्रत्येन दिव्यति इति सती देवी अयं शब्दः संज्ञा शब्दः वर्तते अर्थात योगरूढ़ि शब्दः वर्तते। योगरूढ़ि स्थले पुंबद्भावस्य प्रवृत्तिः न भवति। योगरूढ़ि स्थले यदि पुंबद्भावस्य प्रवृत्तिः स्यात् तर्हि तस्य संज्ञात्वम् एव व्याहन्येत। अतः संज्ञात्व विघातभिया योगरूढ़ि स्थले पुंबद्भावस्य प्रवृत्तिः न वर्तते न भवति। तर्हि सती देवी अयं शब्दः योगरूढ़ि वर्तते। केवलं यौगिकः शब्दः नास्ति अपितु रूढ़ि वर्तते। शिवभट्टस्य अर्धांगिन्याः सती देवी इति नाम वर्तते। अतः संज्ञा शब्दोऽयं संज्ञा शब्दस्थले पुंबद्भावस्य प्रवृत्तिः न भवति अन्यथा संज्ञात्वमेव व्याहन्येत। तस्मात् सती देवी इत्यत्र पुंबद्भावः न जातः। तर्हि सती देव्यास्तु गर्भजः। अधुना अपरं विशेषणं वर्तते रामतो लब्ध जीविकः। अयं नागेशभट्टः कीदृशः? तर्हि रामतो लब्ध जीविकः। रामसिंह नामकः राजा आसीत् शृंगवेरपुरे। शृंगवेरपुर इत्युक्ते प्रयागराजः वर्तते। तस्य समीपे शृंगवेरपुरम् इति नामिका काचित् नगरी अस्ति। तत्रत्यः नृपः आसीत् रामसिंहः। तस्मात् रामसिंहात् लब्ध जीविकः। लब्धा जीविका येन असौ लब्ध जीविकः अर्थात् तदाश्रितः। वृत्ते नागेशभट्टस्य वृत्तेः व्यवस्था रामसिंहस्य राज्ये आसीत् इत्यर्थः। तर्हि इदं विशेषणं किमर्थं? रामतो लब्ध जीविकः इदं विशेषणं किमर्थं नागेशस्य? तर्हि उच्यते वृत्तिं विना धनं विना बुद्धेः स्थैर्यं न भवति। स्वस्य प्रतिभा अपि वर्तते, शास्त्रे परिश्रमः अपि अस्ति। माता एवं च पिता महान अस्ति, किंतु स्वस्य यदि वृत्तेः व्यवस्था न स्यात्, धनार्जनस्य समीचीना व्यवस्था न स्यात्, तर्हि बुद्धेः स्थैर्यं भवितुं नार्हति। धनं विना स्वस्य भोजनादेः व्यवस्था एव भवितुं नार्हति। तर्हि ग्रंथलेखनस्य वार्ता तु दूरे तिष्ठतु। ग्रंथलेखने ग्रंथमुद्रणे तु महद्धनम् अपेक्षते। अयं नागेशेन न केवलम् एक एव ग्रन्थः विरचितः अपितु प्रायः 20 ग्रन्थाः विरचिताः वर्तन्ते। तर्हि 20 ग्रन्थानां मुद्रापणे महद्धनम् अपेक्षते। यदि धनस्य व्यवस्था न स्यात् तर्हि अयं नागेशः ग्रन्थमुद्रापणे समर्थः न स्यात् इति
शङ्कावारणाय धनाभाववान् नागेशः वर्तते इति शङ्कावारणाय रामतो लब्धजीविकः इति विशेषणं नागेशे प्रदत्तम्। तर्हि अत्र प्रश्नः स्यात् इयं शङ्का एव कुतः उदेति? नागेशः निर्धनः इति शङ्का एव कुतः उदेति? एवमपि भवति यत् परम्परातः कस्यचित् धनस्य प्राप्तिः भवति, तर्हि अधुना तस्य स्वस्य वृत्तेः व्यवस्था नास्ति, किन्तु पूर्वजैः यद् धनम् अर्जितं तेन धनेनैव तस्य कार्यं जीवनयापनं सम्यक्तया प्रचलितुं शक्नोति। तर्हि इयं शङ्का एव कुतः जाता? तर्हि उच्यते अयं नागेशभट्टः काश्यां बागीश्वरी मंदिरे निवसति स्म। तदानीं नागेशभट्टस्य पार्श्वे धनं नासीत्। स प्रतिदिनं मणिकर्णिकायां स्नातुं गच्छति स्म। तत्र शवदाहार्थं ये जनाः आगच्छन्तः आसन् ते शवस्य उपरि यत् पिण्डं समर्पयन्ति स्म तत् पिण्डं गृहे आनीय नागेशभट्टः भुङ्क्ते स्म। विद्याध्ययनकाले काश्याम् अध्यापनकाले वा नागेशस्य भोजनव्यवस्थापि नासीत्। अतः अयं नागेशः शवोपरि अर्पितं पिण्डं भुङ्क्ते स्म। तर्हि यदि तादृशी स्थितिः स्यात् कस्यचित् पुंसः कस्यचित् विदुषः, तर्हि सविद्वान् कथं ग्रन्थमुद्रापणे समर्थः स्यात्? अतः तदानीन्तनाः विद्वांसः जानन्ति स्म यत् नागेशस्य भोजन व्यवस्थापि समीचीना न वर्तते। तर्हि अयं ग्रन्थमुद्रापणं कथं कारयिष्यति इति शङ्कायाः अवकाशः आसीत्। तां शङ्काम् अपसारयितुं रामतो लब्धजीविकः इति विशेषणं नागेशे प्रदत्तम्। अयं रामसिंहः कथमासीत्? तर्हि याचकानां कल्पतरुः। रामतो लब्धजीविकः। रामतः इत्यत्र पंचम्यात् तसिल्। रामतः इत्युक्ते रामसिंहात् लब्धजीविकः इत्यर्थः। तर्हि रामसिंहात् इति पंचम्यन्तं पदं वर्तते। तदनुरोधेन याचकानां कल्पतरो इत्यपि पंचम्यन्तं पदमस्ति। तर्हि रामसिंहः कीदृशः आसीत्? तर्हि याचकानां कृते कल्पतरुः, कल्पतरु वृक्ष इव रामसिंहः आसीत्। यथा कल्पतरु वृक्षस्य समीपे यत्किमपि याचते तत्सर्वं कल्पतरु वृक्षः दातुं समर्थो भवति। तद्वदेव अयं रामसिंहः अपि आसीत्। रामसिंहस्य समीपे यत्किमपि याचते तत्सर्वं समर्पयति स्म रामसिंहः इति बोधनाय रामतो लब्ध याचकानां कल्पतरोः इति विशेषणं रामसिंहस्य प्रदत्तम्। इदं विशेषणं किमर्थं? तर्हि इदं विशेषणं दत्तं यत् अधुना रामसिंहात् लब्धजीविकः नागेशभट्टः वर्तते। यदि रामसिंहः कृपणः स्यात्, एवमपि दृश्यते कश्चन धनवान् यदि कृपणः भवति चेत् स सम्यक्तया धर्मकार्यार्थं धनं न प्रददाति। तर्हि अयं ग्रन्थमुद्रापणमपि धर्मकार्यमेव वर्तते। तर्हि तदर्थं ग्रन्थमुद्रापणार्थं कृपणः रामसिंहः धनं न दद्यात्।
यदि रामसिंहः कृपणः स्यात् तर्हि रामसिंहः कृपणः नास्ति इति बोधनाय याचकानां कल्पतरुत्वरूपं विशेषणं रामसिंहस्य कृते प्रदत्तम्। अयं रामसिंहः कल्पतरु न वर्तते, अयं रामसिंहः निर्धनः न वर्तते, अपितु कल्पतरु सदृशः याचकानां कल्पतरु सदृशः याचकानां कृते कल्पतरु सदृशः वर्तते अयं रामसिंहः। अतः सः धर्म कार्यार्थं प्रभूतं धनं ददाति। अस्तु, सः याचकानां कृते कल्पतरुः वर्तते, किन्तु यदि अन्येन यवनेन आक्रमणं कृतं रामसिंहः पराजितः तर्हि तस्य स्वस्य सामर्थ्यं नास्ति, सः तु पराधीनः जातः। तर्हि पराधीनः सन् सः धर्मार्थं धनं दातुं न प्रभवति, तादृशी अपि स्थितिः न वर्तते। तदर्थं विशेषणं दत्तम् अरिकक्षहुताशनात्। रामसिंहः अरिकक्षहुताशनः वर्तते। अरिकक्षहुताशन इत्यस्य कः अर्थः? अरय एव कक्षाः इति अरिकक्षाः, तेषां हुताशनः अरिकक्षहुताशनः। अरि इत्युक्ते शत्रुः, कक्ष इत्युक्ते शुष्कतृणपुञ्जः, शुष्कतृणसमूहः, हुताशन इत्युक्ते अग्निः। तर्हि शत्रुरूप शुष्कतृणपुञ्जस्य कृते अयं रामसिंहः हुताशनः अग्निः वर्तते। यथा अग्निः स्वल्पे एव काले शुष्कतृणपुञ्जं ज्वालयितुं प्रभवति, तद्वदेव अयं रामसिंहः शत्रुरूपं शुष्कतृणपुञ्जं स्वल्पेनैव कालेन ज्वालयितुं जेतुं समर्थो अस्ति। अतः कस्यचित् यवनस्य अन्यस्य नृपस्य वा तादृशं सामर्थ्यं न वर्तते यत् अस्य राज्योपरि आक्रम्य रामसिंहं पराधीनीकृत्य वृत्तेः भङ्गं कुर्यादिति। नागेशभट्टस्य वृत्तेः भङ्गं कुर्यादिति। अतः रामसिंहः अत्यन्तं पराक्रमी वर्तते इति बोधनाय अरिकक्षहुताशनात् इति रामसिंहस्य विशेषणं दत्तं। तर्हि रामसिंहः इदानीं कीदृशः वर्तते? याचकानां कल्पतरुः अरिकक्षहुताशनः रामसिंहः वर्तते। तादृशात् अर्थात् याचकानां कल्पतरोः अरिकक्षहुताशनात् शृङ्गवेरपुराधीशात् रामसिंहतः, रामतः इत्युक्ते रामसिंहतः लब्धजीविकः अयं नागेशः। एतादृश पूर्वोक्त विशेषण विशिष्टः नागेशः लघु शब्देन्दुशेखरं तनुते प्रकाशते। किं कृत्वा? तर्हि फणीशं नत्वा। फणः अस्यास्तीति फणी नागः, फणिनाम् ईशः फणीशः
शेषनागः तर्हि शेषनागावतारभूतं फणीशं भगवन्तं पतञ्जलिं नत्वा लघुशब्देन्दुशेखरं तनुते। अयं लघुशब्देन्दुशेखरः कीदृशः वर्तते? तर्हि अर्थप्रकाशकम् वर्तते। अर्थ इत्युक्ते गूढ़वैयाकरण सिद्धांत प्रकाशकम् अयं प्रकाशकः अयं लघुशब्देन्दुशेखरः वर्तते। अन्यच्च लघुशब्देन्दुशेखरः कीदृशः वर्तते? मनोरमो मार्धदेहम्। मनसः रमा मनोरमा, मनोरमा एव उमा इति मनोरमो मा। मनोरमो मा अर्धं देहः यस्य असौ मनोरमो मार्धदेहः तं मनोरमो मार्धदेहम्। अर्थात अस्य लघुशब्देन्दुशेखरस्य अर्धदेहः अर्धं देहः मनोरमा ग्रन्थः वर्तते। तादृशः लघुशब्देन्दुशेखरः वर्तते। तादृशं मनोरमो मार्धदेहम् अर्थप्रकाशकं लघुशब्देन्दुशेखरम् पूर्वोक्त विशेषण विशिष्टः नागेशः तनुते विस्तारयति इत्यर्थः। अत्र लघुशब्देन्दुशेखरम् इति विशेष्यभूतं पदं वर्तते। तस्य विशेषणद्वयमस्ति, मनोरमो मार्धदेहम् अर्थप्रकाशकम्। तर्हि अधुना लघुशब्देन्दुशेखरे मनोरमो मार्धदेह इत्यस्मिन् शब्दे च श्लेषः वर्तते। अर्थात इदं पदद्वयं द्विविधम् अर्थं प्रतिपादयति। लघुशब्देन्दुशेखर इत्यनेन एकदा शिवरूपः अर्थः प्रतिपाद्यते, अपरः ग्रन्थरूपः अर्थः प्रतिपाद्यते। तर्हि यदा शिवरूपः अर्थः प्रतिपाद्यते तदानीं लघुः विकलात्मकः शब्द इव इंदुः शब्देन्दुः। लघुः शब्देन्दुः शेखरे यस्य असौ लघुशब्देन्दुशेखरः भगवान् शिवः कीदृशः? तर्हि मनोरमो मार्धदेहम्। मनसो रमा मनोरमा, मनोरमा एव उमा इति मनोरमो मा। मनोरमो मा अर्धं देहः यस्य अर्ध शरीरं यस्य तादृशः मनोरमो मार्धदेहः अर्धनारीश्वरः भगवान् शिवः। अर्थप्रकाशकम्। अर्थप्रकाशकम् इत्युक्ते निखिल प्रपंच प्रकाशकम्। भगवान् अर्धनारीश्वरः शिवः निखिल प्रपंच प्रकाशको वर्तते। तस्य भाषा सर्वमिदं विभाति इति श्रुति प्रामाण्या। तस्य ब्रह्मणः प्रकाशेनैव घट्पटादयः प्रकाशिताः भवन्ति इति सामान्यतः श्रुत्यर्थः। तर्हि भगवान् अर्धनारीश्वरः शिवः निखिल प्रपंच जातान् घटपटादीन् प्रकाशयति। अतः अर्थ प्रकाशकम् इत्युक्ते निखिल प्रपंच प्रकाशकम्।
लघु शब्देन्दुशेखरं भगवन्तं शिवम् अस्मिन् पक्षे तनुते इत्यस्य अर्थः स्तौति अयं वक्तव्यः। यतोहि अर्थ प्रकार शिव पक्षे यदा लघु शब्देन्दुशेखर इत्यनेन शिव रूपः अर्थः प्रतिपाद्यते तर्हि नागेशः शिवं तन्तुं न समर्थः। शिवस्तु व्यापकः, सर्वत्र सर्वपदार्थेषु अयं विद्यमानः, तस्य विस्तारः न संभवति। तर्हि तदानीं धातूनाम् अनेकार्थत्वात् तनुते इत्यस्य अर्थः स्तौति, फणिशं नत्वा तादृशं विशेषण विशिष्टं भगवन्तम् अर्धनारीश्वरं शिवं स्तौति स्वाभीष्ट सिद्धये। अयम् अर्थः वर्णनीयः। लघु शब्देन्दु द्वितीयस्मिन् कल्पे लघु शब्देन्दुशेखर इत्यनेन अयं प्रस्तुतः ग्रन्थ एव प्रतिपाद्यते। तदानीं लघुः लघवः च ते शब्दाश्च इति लघु शब्दाः। लघु शब्दा इंदुरिव इति लघु शब्देन्दुः। लघु शब्देन्दुः शेखरे यस्य असौ लघु शब्देन्दुशेखरः। ग्रन्थे मस्तक अस्मिन् पक्षे ग्रन्थे मस्तक धृतत्वारोपः। लघु शब्देन्दुः शेखरे, शेखरे इत्युक्ते मस्तके, यस्य असौ लघु शब्देन्दुशेखरे। तर्हि ग्रन्थस्य मस्तकं न वर्तते खलु, अतः ग्रन्थे मस्तक धृतत्वारोपः करणीयः अस्मिन् पक्षे। तर्हि अस्मिन् ग्रन्थे शब्दाः अल्पीयांसः वर्तन्ते, किन्तु अल्पीयांसः शब्दा अपि गूढ़ान् वैयाकरण सिद्धान्तान् प्रतिपादयति। अतः अर्थ प्रकाशकम् इति विशेषणस्य अस्मिन् पक्षे सार्थक्यं भवति। अत्र शब्द अस्मिन् ग्रन्थे शब्द संक्षेपः वर्तते, अर्थ संक्षेपः नास्ति। स्वल्पैरपि शब्दैः महान्तः वैयाकरण सिद्धान्ताः प्रतिपाद्यन्ते अत्र लघु शब्देन्दुशेखरे ग्रन्थे। अतः ग्रन्थ पक्षे अर्थ प्रकाशकत्व रूप विशेषणस्य सार्थक्यं भवति। तर्हि अधुना यदा लघु शब्देन्दुशेखर इत्यनेन ग्रन्थ रूपः अर्थः बोध्यते तदानीं मनोरमो मार्धदेहः इत्यत्र द्विविधः अर्थः वक्तव्यः। एकः अस्य पूर्वोक्तः अस्य लघु शब्देन्दुशेखर ग्रन्थस्य अर्धभागः मनोरमा ग्रन्थः वर्तते इति पूर्वोक्तः एकः अर्थः। अपरश्च मनसो रमा मनोरमा, मनोरमा एव उमा इति मनोरमोमा, मनोरमोमां द्यति खण्डयति इति मनोरमोमा दा। आतोनुपसर्गे कः इति सूत्रेण कप् प्रत्ययः। मनोरमोमा दा इहा चेष्टा यस्य असौ मनोरमो मार्ध देहः तं मनोरमो मार्ध देहम्। मनोरमो मायाः अर्धं द्यति खण्डयति इति विग्रहे आतोनुपसर्गे कः इति सूत्रेण कप् प्रत्यये मनोरमो मार्धदा इति शब्दः दो अवखण्डने इति धातु वर्तते। तस्मात्
आदेच उपदेशेस इति सूत्रेण आत्वे कृते आत्वनुपसर्गे कः इति सूत्रेण कप् प्रत्यये कृते मनोरमो मार्धदा मनोरमो मायाः अर्धं द्यति खण्डयति इति मनोरमो मार्धदा। तादृशी इहा चेष्टा यस्य असौ मनोरमो मार्धदेह तम मनोरमो मार्धदेहम्। अर्थात अयम लघु शब्देन्दुशेखरः मनोरमायाः अर्धं भागं खण्डयति। अतएव नागेशभट्टः यत्र भट्टोजिदीक्षितेन नागेशभट्टस्य मतैक्यं न भवति, कैयटेन सह वा नागेशभट्टस्य मतैक्यं न भवति। तत्र नागेशभट्टः भट्टोजिदीक्षितस्य मतं कैयटस्य मतं वा खण्डयति। अत्रैव अग्रे अस्माभिः रप्रत्याहार विषये तथा द्रष्टुं शक्यते। कैयट मतानुयायी भट्टोजिदीक्षितः रप्रत्याहारं स्वीकरोति किन्तु नागेशः खण्डयति। तर्हि सिद्धान्तकौमुद्यां भट्टोजिदीक्षितः रप्रत्याहारं उररीचकार किन्तु नागेशभट्टः रप्रत्याहारं नैव स्वीकरोति। अतः मनोरमायाः अर्धभागम् इत्युक्ते भाष्यादि सिद्धांत विरुद्ध भागम अयम लघु शब्देन्दुशेखरः खण्डयति। तर्हि मनोरमो मार्धदेहम् अर्थ प्रकाशकम गूढ़ वैयाकरण सिद्धांत प्रकाशकम लघु शब्देन्दुशेखरम लघु शब्देन्दुशेखर नामकम ग्रंथम नागेशः तनुते इति मंगलत्रयस्य अर्थः। अधुना मंगलाचरणं कृत्वा नागेशभट्टः भट्टोजिदीक्षितकृतस्य मंगलश्लोकस्य व्याख्यां कर्तुं भूमिकां रचयति। तत्र नागेशभट्टैः अत्र उक्तं ग्रंथ समाप्ति ग्रंथ प्रचारादि प्रतिबंधक दुरित प्रशमाय समुचित ऋषित्रय नमस्कार रूपं मंगलम आचरन् शिष्य शिक्षायै व्याख्यात्रि श्रोत्रिणाम् अनुसंगतो मंगलाय च निबध्नाति मुनित्रयम् इति। तत्र सिद्धांत कौमुद्यां भट्टोजिदीक्षितैः मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते इति मंगलाचरणं कृतम्। तत् मंगलाचरणं किं धिया कृतम्, तस्य मंगलाचरणस्य किं किं प्रयोजनं वर्तते इति प्रतिपादयितुम् इयं पंक्तिः अत्र समागता। सामान्यतः समाप्तिकामो मंगलमाचरेत् विघ्नध्वंसकामो मंगलमाचरेत् इति मंगलस्य फल प्रतिपादकं शिष्टाचारानुमितं वाक्यं वर्तते। समाप्तिकामनया विघ्नध्वंसकामनया वा मंगलम् आचरितव्यम्। तर्हि ग्रंथ समाप्ति ग्रंथ प्रचारादि प्रतिबंधक दुरित प्रशमाय ग्रंथ समाप्ति प्रतिबंधक दुरित प्रशमाय ग्रंथ समाप्तिं प्रति ये
प्रतिबन्धकीभूताः विघ्नाः, दुरित शब्दस्य अर्थः विघ्नः, तर्हि ग्रन्थसमाप्तिं प्रति ये प्रतिबन्धकाः अर्थात प्रतिबन्धकीभूताः दुरिताः विघ्नाः सन्ति, तेषां प्रशमाय शान्ताय दुरितकरणाय मुनित्रय नमस्कारात्मकं मंगलम भट्टोजिदीक्षितेन आचरितम्। पुनश्च ग्रंथ प्रचारादि प्रतिबंधक दुरित प्रशमाय ग्रंथ प्रचारादिं प्रति ये प्रतिबंधकाः विघ्नाः सन्ति, तेषां विघ्नानां प्रशमाय शान्ताय दूरीकरणाय ऋषित्रय नमस्कार रूपं मंगलम भट्टोजिदीक्षितैः आचरितम्। तर्हि अधुना भट्टोजिदीक्षितेन कृतस्य मंगलस्य द्विविधं प्रयोजनम् अस्ति इति नागेशभट्टैः इदानीं पर्यन्तं प्रतिपादितम्। ग्रंथ समाप्ति प्रतिबंधक दुरित प्रशमाय ग्रंथ प्रचारादि प्रतिबंधक दुरित प्रशमाय ऋषित्रय नमस्कार रूपम समुचित ऋषित्रय नमस्कार रूपम मंगलम भट्टोजिदीक्षितैः आचरितम्। तर्हि तेन आचरितेन मंगलेन निर्विघ्नतया सिद्धांत कौमुदी ग्रंथस्य समाप्तिः जाता। एवंच कौमुद्याः महान् प्रचार प्रसारश्च वर्तते इति अस्माभिः इदानीं द्रष्टुं शक्यते। अतः एतत् प्रयोजनद्वयं नूनं भट्टोजिदीक्षित कृतस्य मंगलस्य वर्तते इति अस्माभिः अवगन्तुं शक्यते। तर्हि अधुना एतद्द्वयमेव प्रयोजनमासीत्। तर्हि समुचित ऋषित्रय नमस्कार रूपं मंगलं ग्रन्थे किमर्थं भट्टोजिदीक्षितैः कृतं? ग्रन्थात् बहिः स्वगृहे मंदिरे वा कृतेनापि मंगलेन अस्य प्रयोजनद्वयस्य लाभः भवितुमर्हति। ग्रन्थे मंगलं किमर्थं कृतं? तर्हि उच्यते शिष्य शिक्षायै। शिष्याः अपि एवं कुर्युः इति शिक्षायै शिक्षां दातुं ग्रन्थे भट्टोजिदीक्षितैः मंगलं कृतम्। ग्रंथ निर्माणात् पूर्वम् अस्माकम् आचार्याः मंगलाचरणं कुर्वन्ति स्म। अतः अस्माभिः शिष्यैरपि ग्रंथ निर्माणात् पूर्वं मंगलाचरणं कर्तव्यम्। इयं शिक्षा ग्रन्थे मंगलाचरण संपादनेनैव प्राप्तुं शक्यते। अन्यथा यदि ग्रन्थे मंगलाचरणं न स्यात्, ग्रन्थात् बहिः स्वगृहे मंदिरे तीर्थ विशेषे वा मंगलाचरणं भट्टोजिदीक्षितैः कृतं, तर्हि इयं शिक्षा न स्यात् शिष्याणाम्। अथ च भट्टोजिदीक्षितः आस्तिकः आसीत् न वा इति संशयः अपि स्यात्। यथा किरणावल्यां मंगलाचरणं न वर्तते, तर्हि किरणावली ग्रंथ प्रणेता आचार्यः बौद्धः आर्यो वा इति संशयः इदानीं वर्तते। तस्य निश्चयः न जातः। तदवत् अत्रापि संशयः स्यात् यत् अयं भट्टोजिदीक्षितः वैदिको अस्ति न वा, आस्तिको अस्ति न वा, वेद समर्थको वर्तते न वा इति संशयः स्यात्। तादृशस्य संशयस्य निवारणार्थं
पुनः व्याख्यानं प्रमाणान्तरस्य च अपेक्षा स्यात्, व्याख्यानस्य अपेक्षा स्यात्, तथा सति महद्गौरवम्। अतः शिष्य शिक्षायै तादृश संशय निवारणाय च ग्रन्थे एव मंगलाचरणं कृतम्। तर्हि समुचित ऋषित्रय नमस्कार रूपं मंगलम आचरन् शिष्य शिक्षायै। तर्हि उच्यते यदि शिष्येभ्यः एव शिक्षा दातव्या आसीत्, कीदृशी शिक्षा? ग्रंथ निर्माणात् प्राक् मंगलाचरणं कर्तव्यम्, एतादृशी शिक्षा शिष्येभ्यः दातव्या आसीत्। तर्हि सा शिक्षा तु परंपरातः अपि प्राप्तुं शक्यते। भट्टोजी दीक्षितः स्वशिष्येभ्यः तादृशीं शिक्षां दातुं शक्नोति स्म। शिष्यः स्वशिष्येभ्यः, स्वशिष्यः स्वशिष्येभ्यः, एवं परंपरातः अस्माभिः प्राप्तुं शक्यते स्म। तर्हि ग्रन्थे पुनः ग्रन्थे मंगलाचरणं किमर्थं कृतं? तर्हि तस्य समाधानाय उच्यते व्याख्यातृ श्रोतॄणाम् अनुसंगतो मंगलाय च। चकारः समुच्चयार्थः वर्तते। ग्रन्थे मंगलाचरणस्य ग्रन्थे कृतस्य मंगलाचरणस्य इत्युक्ते ग्रन्थे मंगलाचरणं ग्रन्थघटिकी भूतं किमर्थं भट्टोजी दीक्षितः अकरोत्? तर्हि तस्य प्रयोजनद्वयं वर्तते। शिष्य शिक्षायै व्याख्यातृ श्रोतॄणाम् अनुसंगतो मंगलाय च। तर्हि परंपरातः तादृशी शिक्षा शिष्येभ्यः दातुं शक्यते स्म भट्टोजी दीक्षितैः, किन्तु एकम् अपरमपि प्रयोजनं वर्तते। तस्य प्रयोजनस्य सिद्धिः ग्रन्थात् बहिः मंगलाचरणे कृते सति न प्राप्तुं शक्य, ग्रन्थस्य सिद्धिः न कर्तुं शक्यते स्म। तत् प्रयोजनं किं? तर्हि व्याख्यातृ श्रोतॄणाम् अनुसंगतो मंगलम मंगल रूपं प्रयोजनम्। अधुना ये व्याख्यातारः सन्ति, भवन्तः श्रोतारः वर्तन्ते, तर्हि पातञ्जले महाभाष्ये इति पदश्रवणेन महात्मनां नाम संकीर्तनमपि पुण्याय भवति, नाम श्रवणमपि पुण्याय भवति इति स्मृति वचन प्रामाण्यात् भवतां श्रोतॄणां सर्वेषां मंगलं जातम्। अहं तादृशं पदम् उच्चारितवान्, तर्हि ममापि मंगलं जातम्। तर्हि इदं मंगलम् अनुसंगतः इदं मंगलं जातं। यथा विक्रेतुं कश्चन दधि नयति, तर्हि विक्रेतुं नीयमानस्य दध्नः दर्शनेन यथा मंगलं जायते, मंगलार्थं दधि आनीतं न वर्तते, दधि विक्रेतुमेव आनीतं वर्तते, तथापि विक्रेतुं नीयमानस्य दध्नः दर्शनेन यथा मंगलं तद्वत् अत्र अनुसंगतः महात्मनां नाम संकीर्तनेन मंगलं जायते व्याख्यातृ श्रोतॄणाम्। एतादृशं प्रयोजनं ग्रन्थात् यदि बहिः मंगलं कृतं स्यात्, तर्हि एतादृशं प्रयोजनं साधयितुं न शक्यते स्म। अतः व्याख्यातृ श्रोतॄणाम् अनुसंगतो मंगलाय च ग्रंथघट्कीभूतं मंगल पद्यं भट्टोजी दीक्षितेन कृतम् इति नागेश भट्टस्य आशयः। तर्हि अत्र ग्रंथ समाप्ति ग्रंथ प्रचारादि प्रतिबंधक दुरित प्रशमाय समुचित ऋषित्रय नमस्कार रूपं मंगलम् आचरन् शिष्य शिक्षायै व्याख्यातृ श्रोतॄणाम्
अनुसंगतो मंगलाय च निबध्नाति ग्रंथ घटकी भूतं करोति भट्टो जिदीक्षिता मुनित्रयम् इति। मन्ये हम कालः जातः, अतः छात्राणाम् अन्यत्रापि पाठः स्यात्, तर्हि आचार्याणाम् आज्ञा स्यात्, तर्हि अत्रैव पाठं समापयामि। नत्वा तर्हि श्वः फणीसमावेशस्तनुते अर्थप्रकाशकम् मनोरमो मार्धदेहं लघुशब्देन्दुशेखरम्। श्रीगुरुभ्यो नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्ताम् शारदां प्रणमामि।